वरुणस्य हरिशिवति वरुणस्य हरिशिति वरुणस्य हरित सदमसीदः चंदन दोनों कलश में डाला एक तनी। ओम त्वां गन्धर्वायोक्षसे त्वां बृहस्पतिः सोमो राजा विद्माचेक्षसोः चन्दनं समर्पयामि। सर्वौषधि सर्वौषधि डालो बाबू। ओम यायोखदेः प्रवाजातं देवस्यं जिग्रासे पुरा ग्रीष्मै समुष्णं सह गुं शतं जन्मासि शतं च समर्पयामि। दुर्ग फुलगा तले दूध डाल दिलो कलसा में। ओम कैण्डात् कैण्डात् परुहन्ति परुखः परस्परे वानुसहस्रेण शतेन च दुर्वां प्रं समर्पयामि। श्रीं वामपदे वरुणाय नमः। डला जा। ओम या औषधेः जावृतं तेषां क्षेत्राजेश्वर सत्यं सन्मानि जः तनि तनि अक्षर डालेक बा। ओम पवित्रैस्तो विष्णुभ्यो सवितुर्वः परशुवा उत्पुनाम्यां छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपते पवित्रपूतस्य यत्कामः पुनेत छकियं मह पंचपल्लू शनिमह। अरे ओहि में सटा के कौन से कुर्सियां दे अंदर नहीं करे के हो गए। पान के पत्ता में से तुर डाले के बाद। ओम याय फलिनाः पुष्पाणदेशं तेतं प्रविशा पुष्पाणि कृष्णा तेतं सुविशेषः पंचरतन। ओम हरिः ओम माह ओम परिजातेः कर्मिशमत्यापिवीक्षं ददेशं रत्नानि ददा सुशेषुः। पैसा कसरी डला गेल बोलू। हरि ओम। अच्छा तुमने ठीक है डलवाओ। कलसों में डाल दो बाद तन सु कलसे के नीचे अनाज में धर दो। बस कलसों के नीचे डाल सब पूरा गिरा दी प्लास्टिक अलग कर दो। हो गए। चलिए अब ढकना उठा के ऊपर धर दो। ढकना उठा के अपना अपन सामने धर दो। ओम पूर्णादेवीः प्राप्ता सपूर्णा प्रायशं शेषा वृक्षं दोषं सक्रीतः। अब ओकर नारियल जौन धइल बा हेंगा स्पर्श करी। ओम श्रीयस्य लक्ष्मीयस्य वासवे होरात्रे नक्षत्राणि देवा विवीक्षन्ति तं सर्वलोकाय मखाणः। गोड़ लागी। अब जेवा दूधना अक्षत लेके ऊपर छोड़ दे। ओम नमो नमस्ते स्फटिक प्रभाय सुस्वेधाराय सुमंगलाय शोभासहस्रासनाय जलाधिनाथाय नमो नमस्ते। सांगम सपरिवारम सशक्तिम भवायामि स्थापयामि पूजयामि। आम के पत्ता से दो बार जल छोड़िए ऊपर नारियल पर। ओम इदं वाद्यो वाद्य समर्पयामि हस्ते अर्घ्य समर्पयामि मुखे आचमनीयं समर्पयामि सुदोदक स्नानीयं समर्पयामि। पंचामृत में से तन चढ़वा दो। ओम इदं पंचामृतं स्नानार्थं समर्पयामि। श्री पंचामृतं स्नानीयं समर्पयामि। श्री अपाम्पते करुणाय नमः। या गच्छयति त्वं मनोरजो देजुर्माजस्य बृहस्पति तनोतरिष्टं यज्ञं समेमं दातु विश्वे देवा समानो प्रतिष्ठा प्रतिष्ठा प्रतिष्ठा। ओम हरि ओम। सर्वोपचारार्थे चंदन अबीर हरदि दोनों पर नारियल पर चढ़ा दो। ओम सर्वोपचारार्थे गंधाक्षतं समर्पयामि। श्री अपाम्पते करुणाय नमः। या गच्छयतिष्ठ मम पूजा घ्राणां सुप्रसन्नो भवः सर्वबाधा निर्मुक्तो धनधान्यं सदा निमितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। मंगलं भगवान् विष्णुः मंगलं गरुडध्वजः मंगलं पुण्डरीकाक्षः मंगलाय तनुहरि। सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरणे त्र्यम्बके गौरी नारायणे नमस्तुते। तदेव लग्नं सुदिनं तदेव चार अद्य पर अच्छा छोड़वाओ। चंद्रबलं ताराबलं तदेव लक्ष्मीपते ते युग्मं स्मरामि। एगो फूल में से चढ़ा दिलो दोनों पर। सर्वोपचारार्थे गंधाक्षतं समर्पयामि। पाम्पते वरुणाय नमः। पुष्पमल्लादि सुगन्धिनं समर्पयामि। पाम्पते वरुणाय नमः। तनि है पंचमेवा में से दोनों पर चढ़वाओ। काजू किशमिश मिश्री पद्योः समवर्ततन् पद्माभ्यां श्रोत्रां तथा लोकाङ्गकल्पयन्नः। नैवेद्यं समर्पयामि ततः फलं समर्पयामि। फलान्ते आचमनीयं जलं।